सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कदाचित् काचित् बालिका पित्रे त्रिभ्यः पितृव्येभ्यः च पाथेयं स्वीकृत्य कृषिक्षेत्रं गच्छन्ती आसीत्। मार्गे गमनसमये काचित् शिला पादेन घट्टिता अभवत्। यदि एषा मार्गे स्यात् तर्हि अन्ये अपि घट्टनं प्राप्य वर्णिताः भवेयुः इति विचिन्त्य सा बालिका पाथेयपात्रं पार्श्वे संस्थाप्य खनित्रेण तां शिलाम् उत्खातुं प्रयासं कृतवती। यदि एषा मार्गे स्यात् तर्हि अन्ये अपि घट्टनं प्राप्य व्रणिताः भवेयुः इति विचिन्त्य सा बालिका पाथेयपात्रं पार्श्वे संस्थाप्य खनित्रेण तां शिलाम् उत्खातुं प्रयासं कृतवती। आश्चर्यं नाम तस्याः शिलायाः स्पर्शतः खनित्रं सुवर्णमयं जातम् आसीत्। एतद् दृष्ट्वा महत् आश्चर्यम् अनुभवन्ती सा धावन्ती क्षेत्रं गत्वा पितरं पितृव्यान् च प्रवृत्तं सर्वं निवेद्य सुवर्णमयतां गतं खनित्रं दर्शितवती। पितृव्यादयः अपि आश्चर्यम् अनुभूतवन्तः। तया सह शिलासमीपम् आगत्य अन्येन खनित्रेण शिलाम् उन्मूलयितुं प्रयासं कृतवन्तः। तस्मात् तेषां खनित्रमपि सुवर्णमयं जातम्। कृद्दालादीनाम् अपि एषा एव गतिः जाता। तदा तैः ज्ञातं यत् एषा सामान्यशिला न, अपि तु स्पर्शमणिः इति। ते महता प्रयासेन तां स्पर्शमणिरूपां शिलाम् उत्खाय गृहम् आगताः। चर्चया तैः निर्णीतं यत् एषः स्पर्शमणिः सुवर्णतां गताः खनित्रादयः च राज्ञे अर्पणीयाः इति। ततः ते राजसमीपं गत्वा सर्वं निवेद्य स्पर्शमण्यादिकं राज्ञः पुरतः स्थापितवन्तः। राजा स्पर्शमणिं सुवर्णं वा न स्वीकृतवान्। सः अवदत्, भवन्तः शुद्धहृदयाः। एतद् दृष्ट्वा अहं सन्तुष्टः अस्मि। स्पर्शमणिकारणतः प्रभूतं सुवर्णं प्राप्तं भवद्भिः। अतः अत्याशया अलम्। इतोपि अधिकं सुवर्णं प्राप्तुं प्रयासः मास्तु। यद् सुवर्णं प्राप्तं तस्य उपयोगेन भवन्तः जनहितकार्यं कुर्वन्तु, कासारादिकं निर्मान्तु इति। ततः प्रत्यागताः ते सुवर्णव्ययेन चतुरः विशालान् कासरान् निर्मितवन्तः। तस्मात् तेषां नामानि विख्यातानि जातानि। तैः निर्माताः वूढासागरः, सरमनसागरः, कैरायीसागरः, कुण्डमसागरः इत्येते चत्वारः विशालसरोवराः अद्यापि पाटनक्षेत्रे सुस्थितौ एव सन्ति।